ഓം നമോ ഭഗവതദേവാണീയം ദശകം ഇരുപത്തി ഏഴ് ക്ഷീരാബ്ദിമനം കൂർമാവതാച ദുർവാസാസുരവനിതമാല്യം സ്വയം പദയ नागेन्द्रप्रतिमृदिते शापशक्रम् काक्षान्ति स्तुतितरदेवतां शजानाम् शापेन प्रथितजरेधनर्जजेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवाः नर्वाणप्रभव ब्रह्माद्ये स्तुतमहिमा चिरं तदानीं प्रादुष्यन् वरदपुरः परेण पीयूषं परिमथते तिवस्त्यशास्त्वम् सन्धानं कृतवति दानवैस्सुरौघे मन्थानं मयति मदेन भ्रष्टेऽस्मिन् पतनमिवो त्वहं खगेन्द्रे सत्यस्त्वं विनिहितवान् पयः पयोऽधौ आधायत्रुतमथवासु किं वरत्राम् पाधोऽधौ विनिहित जा प्रारब्धे मधनविधौ सुरासुरैस्तैः व्याजत्वं भुजगमुखे करोऽसुरारः क्षुब्दाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषी कमठतनुर्कठोर पृष्टां सर्वत्र गोविन्दनामसंकीर्तनं गो गोविन्द गोविन्द नारायन, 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 भगवान की जय वज्रिस्रतर कर्तरेण विष्णु विस्तरा पिगतल अंबोधे कुहरगतेन वर्षण नर्मग्नं क्षिषिधरनाथमं विनेध उन्मग्ने झटिति तदा धरा धरेन्द्रे नर्मेधुदृढमिकसम्मदेन सम्मदेन आविष्यन्ति तयगणेऽपि सर्पराजे वैवश्यं परिशमयज्ञवृथस्तान् उद्दामभ्रमणजगोन्यमद्गिरीन्द्रे स्थिरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिषाद प्रमोदात् उद्भ्रान्तानुरूपात्तपुष्पवर्षाः दैत्यमुखे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्याता किल देव वा